श्रीशङ्कराचार्यकृत श्रीपाण्डुरङ्गाष्टकम् महायोगपीठे तटे भीमरत्या वरं पुण्डरीकाय दातुन्मुनीन्द्रे समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् झटित्वा सम् नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं पिष्टकायां समन्यन्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं प्रमाणं भवाब्देरिदं मामकानाम् नितम्बा कराभ्यां धृतो येन तस्मात् विधाधूर्तसस्ते द्रुतो नाभिकोश परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् स्फुरत्तौस्तभपालत्कृतं कण्ठदेशे श्रियाजुष्टकेयूरकं श्रीनिवासम् शिवं वरं लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् शरच्चन्द्रबिम्बावनं चारुहासं लसत्कुण्डलाक्रान्तगण्डस्थलान्तम् जपारागबिम्बाधरं पञ्जनेत्रम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् किरीटोज्ज्वलत्सत्त्वदिप्रान्तभागम् सुरैरचितदिव्यरत्नेरनर्घै त्रिभङ्गाकृतिबहर्माल्यावतन्तम् परभ्रं भजे पाण्डुरङ्गम् विभुवेणुनादं चरन्तं दुरन्तम् स्वयं लीलयागोपवेशं दधानं गवां वृन्दकानन्ददं सारुहासं परभ्रं भजे पाण्डुरङ्गम् अजं रुक्मिणीप्राणसञ्जीवनन्तम् परं धामकैवल्यमेकं तुरीयम् प्रसन्नं प्रपानार्तिहं देवदेवं। परब्रह्मलिङ्गं भजे पाण्डुरङ्गम् स्तवं पाण्डुरङ्गस्य वैपुण्यदम्ये पठन्ते क्वचित्तेन भक्त्या च नित्यम् भवाम्बो निधिन्ते प्रीतित्वात्मकाले हरेरालयं शाश्वतं प्राप्नुवन्ति इति श्रीपरब्रह्म श्री श्रीपाण्डुरङ्गमाष्टकं सम्पूर्णम् श्री स्वामी समर्थ